ब्रह्मधार्मिक विप्रभ्रः ननु इत्यतः आरम्भः ननु तात्पर्यशक्तिः अपर्यवसिता विवक्षया वृत्तधार्मिक तदादिपदार्थानन्वय रूप मुख्यार्थ वादबलेन विरोध निमित्तया विपरीत रक्षणया च वाक्यार्थीभूत निषेध प्रतीतिम् अभिहितान्वय दृशा करोति इति शब्दशक्तिमूल एव सोऽर्थः एवं अनेन उक्तम् इति व्यवहारः तन्न वाच्यातिरिक्तः अन्यः अर्थः मीमांसकाः इदानीं प्रविष्टाः नूतनकालस्य गोष्ठी मीमांसकाः प्रविष्टाः किमुक्तं भवता किमुक्तम् इति गर्जनं कृतवन्तः नूतनकाराः भीतः इत्युक्ते काका अस्ति इत्यादिकं कृतवन्तः तत्रापि भाष्टा ननु तैः उक्तं विधिः वाक्ये दृश्यते वाक्यस्तरे दृश्यते प्रतिषेधः व्यङ्ग्यार्थः इति भवद्भिः उक्तं न अयं व्यङ्ग्यार्थः यतोहि तेषां मते तात्पर्यशक्तिः स्वीकृता अभिहितान्वयवादः इत्यस्य अर्थः एव अभिहिते सति अभिहितान्वयवादः अभिहितान अर्थान अन्वय अभिहितान्वयवादः अर्थात सर्वेषु शब्देषु स्वकीया सूचीया अभिधा शब्दे उच्चार्यते सति सा तुमर्थं प्रतिपाद्य विरता भवति चैत्रः ग्रामं गच्छति इति कश्चित् वदति चैत्रशब्दः स्वार्थं प्रतिपाद्य शब्दः अभिधया शक्त्या स्वार्थं प्रतिपाद्य विरतः ग्रामशब्दः अपि गच्छति शब्दः तर्हि किं जातम् चैत्रो ग्रामं गच्छति रामो ग्रामं गच्छति चैत्रो ग्रामं गच्छति चैत्रनामकः कश्चित् जनविशेषः वाच्यार्थः ग्रामः जनपदः स्वार्थाः शब्दैः प्रतिपादिताः अभिधया अभिधा तु विरता शब्दबुद्धिकर्मणां विरम्य व्यापाराभावः नाम एतत् तात्पर्यम् अभिधा वा भवतु लक्षणा वा भवतु स्वकार्यं कृत्वा पुनः कार्यान्तरं आरभते एते वाक्यार्थाः लब्धाः किन्तु यः वाक्यार्थास्माभिः स्वीकृतः वाक्यार्थः न अभिधया प्रतिपाद्यते अभिधया प्रतिपाद्यते वाक्यार्थः वाक्यार्थ प्रतिपादनं कथम् इति प्रश्ने अस्ति तात्पर्यशक्तिः वाक्यार्थं जनयति इति वदति तात्पर्यशक्तिः अत्र प्रतिपादितानां वाक्यार्थाः परस्परं सम्बन्धं कल्पते सम्बन्धे कल्प्यते सति अर्थाः अखण्डाः भवन्ति परस्परं सम्बद्धत्वात् अखण्डता तत्र उत्पद्यते अखण्डार्थः वाक्यार्थः तर्हि अभिधा वाक्यार्थं न करोति तात्पर्यशक्तिः वाक्यार्थम् आविष्करोति इति मीमांसकाः तत्र भाष्याः वदन्ति प्राभाकराः तद् अङ्गीकुर्वन्ति
किन्तु भ्रमधार्मिकविप्रब्धः इत्यादि स्थले किं भवति? दृप्तसिंहः, धार्मिकः इत्यादि विरुद्धपदानि उक्तानि सन्ति। दृप्तसिंहः अस्ति, अयं तु धार्मिकः। धार्मिकाः प्रायः भयानवः भवन्ति, धार्मिकाः धैर्यशालिनः न भवन्ति। स्वयम् आत्मरक्षणादिकं कर्तुं न शक्नोति, बहु दुर्बलाः भवन्ति। दृप्तसिंहः अस्ति, ये धार्मिक इत्यादि संबोधनं दृश्यते। एवं दृप्त धार्मिक सदापि सः शुनकः, शुनकादेव विवेति अयं दृप्तसिंहात् कुतः न विवेति? तस्मात् भ्रम इति वाच्यार्थः यः लब्धः सः बाधितो भवति, मुख्यार्थबाधः तत्र भवति। दृप्तधार्मिक पदादिपदार्थः शुनकः इत्यादि प्रयोगः कृतः। तेन ज्ञायते शुनकात् विभेति अयं जनः, दृप्तसिंहात् कुतो न विभेति? तर्हि भ्रमं तु बाधितं भवति। दृप्तधार्मिक कदादिपदार्थ अनन्वयरूप मुख्यार्थबाधः भवति। दृप्तधार्मिकः अयमेवम् इति अन्वयः न भवति। मुख्यार्थबाधबलेन विरोधनिमित्तया विपरीतलक्षणया विपरीतलक्षणा इति अस्माभिः पूर्वं दृष्टमासीत्। उपकृतं बहु तत्र किम् उच्यते? वैपरीत्यसम्बन्धेन लक्षणा स्वीक्रियते इत्यस्ति। वैपरीत्यसम्बन्धः कथमुच्यते? विरोधः अस्ति चेत् उच्यते। विरोधनिमित्तया विपरीतलक्षणया विरोधः अत्र दृश्यते। दृप्तसिंहः धार्मिकः, धार्मिकः अयं मशकादपि विभेति, विभीर्णादापि विभेति। बहु विलक्षणाः गौः पुरस्तात् आगच्छन्ति, ते तत्र समीपम् आगच्छति, गौः स्वयं गच्छन्ति, वृद्धा सा पुनः महती भीतिः। किमर्थं धार्मिका तथा अनुभवं न चलति? विरोधनिमित्तया विपरीतलक्षणया वाक्यार्थीभूत निषेधः, वाक्यार्थः अत्र निषेधः, अर्थात् वक्तुम् इष्टः अर्थः निषेधः, मा भ्रम अत्र निषेधरूपी अर्थात् वाक्यार्थीभूतः निषेधः यः अस्ति तस्य प्रतीतिम् अभिहितान्वयदृशा करोति। अभिहितान्वयवादः यः अस्ति तत्र एवं भवति। भ्रमधार्मिक इत्यादि वाक्यं पुनः तत्र भ्रम अदपि धार्मिक इत्यादि वाच्यार्थः लब्धः। अत्र किं भवति? तात्पर्यशक्तिः अर्थानां सम्बन्धं कर्तव्यं भवति। तदा दृप्तसिंहः इत्यादि शब्दाः भ्रम इति उच्यते। अर्थानां मध्ये विरोधः जातः, तस्मात् तात्पर्यवृत्तिः अर्थान् संयोजयितुं सूत्ररूपेण तत्र संयोजयितुं न पारयति, प्रवृत्ता वस्तुतः कर्तुं न पारयति। तेन तदा विरोधसम्बन्धेन अस्माभिः किं क्रियते? अतस्तु इत्यस्य मा अतस्तु धार्मिक इत्यादि शब्दाः सन्ति एव। अर्थात् शुनकः मारिकः इदानीम् अयं लक्ष्यार्थः
तात्पर्यशक्तिः किं करोति अत्र वाक्यार्थं कर्तुं प्रवृत्ताः भग्नाः विरोधः इदानीमत्र ईदृशे अर्थे स्वीक्रियते विरोधः भवति विरोधनेत्र नास्ति तत्र तात्पर्यबुद्धिः किं करोति अर्थात् संयोजयति वाच्यार्थः यच्छति अभिहितान्वयदृशा अन्वयं सम्पादयति अभिहितेषु अर्थेषु तत्तु तेषाम् अन्वयं करोति तात्पर्यशक्तिः यत्परशब्दः सः शब्दार्थः अभिहितान्वयदृशा वाक्यार्थीभूत विषयप्रतीतिं करोति शब्दशक्तिमूल एव भवति एवं शब्दशक्तिमूल एव अयमस्ति अर्थात् अर्थशक्त्या न गम्यते अर्थशक्त्या गम्यते चेत् व्यङ्ग्यार्थः भवति शब्दशक्तिमूलः अयमर्थः नाम शब्दस्यैव सामर्थ्यात् गम्यते अयमर्थः अर्थात् अयं लक्ष्यार्थः विपरीतलक्षण विपरीतलक्षणेन अत्र लक्ष्यार्थः स्वीकरणेन अयं प्रतिषेधरूपी उपकृतम् इति अपकृतम् इति स्वीक्रियते विरोधप्रतीतिः अस्ति धार्मिक इति प्रयुज्यते दुःखसंहारि स्थाने पुनः भ्रम इत्युच्यते विरोधप्रतीतिः तद् महाभ्रम इति लक्ष्यार्थः भवति एवम् अनेन उक्तम् इति व्यवहारः लोके तथा अस्ति उपकृतं बहुत्र किमुच्यते इत्यादिषु तेन एव उक्तं वस्तुतः अन्यत् सहकारः त्वया प्रदत्तः इति उक्तं किन्तु तादृश उक्त्या सः अपकारः एव त्वया कृतः इति उक्तम् इति लोके व्यवहारः प्रणामः तव सङ्गः पर्याप्तः अस्ति अन्तिमः प्रणामः भवतः इति उचितः प्रणामेन विवक्ष्यते एवं तेन उक्तम् तद् न वाच्यातिरिक्तः अन्यः अयं वाच्यातिरिक्तः अर्थः न भवति लक्ष्योऽपि वाच्यातिरिक्तवान् न भवति अभिधानपुच्छभूतत्वात् लक्षणाय अभिधायाः एव परिणामान्तरं लक्षणम् वाच्यातिरिक्तः अर्थः अयं न भवति मीमांसकाः सभायाम् उक्तवन्तः मीमांसकाः प्रशंसनीयाः अपौरुषे वाक्यस्य तात्पर्यं निर्णेतुं प्रवृत्ताः अतएव मया उक्तं चैत्रो गच्छति इत्यादि ग्रामस्य लौकिकवाक्यं न वर्तते इदानीं चैत्रशब्दस्य यज्ञत् दत्तः इत्यपि वा वक्तुं यज्ञसम्बन्धः इति भवति अभिनवोक्ताचार्यैर्युक्तं न एतत् यत् भवद्भिः इदानीम् उक्तं तद् न सङ्गच्छति त्रयोः अत्र व्यापाराः संवेद्यन्ते व्यापाराः अत्र त्रयः संवेद्यन्ते ज्ञायन्ते पदार्थेषु सामान्यात्मसु अभिनवव्यापारः समयापेक्षया अर्थावगमनशक्तिः अभिधाय समयशब्दस्य संकेतः इत्यर्थः नयः इत्यपि अर्थः यत्किञ्चित् भवति यतोहि
गोचरकाराः मध्यममार्गमाश्रितवन्तः। सङ्केतानुसारेण शब्दः अर्थं प्रतिपादयति इति नैयायिकाः वदन्ति। अयम् ईश्वरकृतसङ्केतः। वैयाकरणाः वदन्ति अनादिवृद्धव्यवहारतः एव अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति स्थितिः। तत्र ईश्वरः सङ्केतं कृतवान् इति गौरवं मीमांसकाः अपि तथैव वदन्ति। तर्हि अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति नयस्तु सर्वैः स्वीकरणीयमेव। नयः अयं वृद्धव्यवहारतः सिद्धो वा ईश्वरसङ्केतात् सिद्धो वा अन्यः आवश्यकः। यः कश्चन पक्षः अन्यः पृच्छते। गोचरकारयुक्तं समयः सिद्धान्तः नयः इत्यपि अर्थः सङ्केतः इत्यपि समयशब्दस्य अर्थः। कोशमवलोकयन्तु समयः सङ्केतः। कस्मिंश्चिदपि दुःखं नास्ति। तथा नारदः भक्तिर्नाम सात् परमप्रेमरूपा च इति उक्तम्। अस्मिन् परमप्रेमरूपा भक्ति। अस्मिन् नाम कस्मिन् न उक्तं शिवे वा विष्णो वा न उक्तं चतुरा। त्रयः अत्र व्यापाराः सन्ति। नारदः मूर्खः इति चलच्चित्रेषु वदन्ति। बहु चतुरः नारदः। त्रयोः अत्र व्यापाराः संयोज्यन्ते। पदार्थेषु सामान्यात्मसु अभिधाव्यापारः। सामान्यार्थः नाम शब्दस्य स्वभावसिद्धः अर्थः, यः कोशानि तस्माभिः लब्धुं शक्यते। वाक्यार्थः सामान्यात्मसु पदार्थेषु अभिधाव्यापारः। अभिधा किं करोति? समयापेक्षया अर्थावगमनशक्तिः अभिधा। समयापेक्षया सङ्केतापेक्षया अथवा अनादिवृद्धव्यवहारापेक्षया अर्थावगमनसामर्थ्यं शब्दनिष्ठम् अभिधा उच्यते। समयश्च तावति एव न विशेषांशः। समयः सङ्केतः तावती नाम सामान्यरूपे अर्थे एव वाच्यार्थे एव न विशेषांशः। यदा सामान्यरूप वाच्यार्थः अस्ति ततः अपि तस्य विलक्षणार्थः विवक्षितः अस्ति चेत् सः विशिष्टः अर्थः। तत्र अभिधा न प्रवर्तते। विशेषे न भवति। आनन्द्यात् व्यभिचाराश्च एकः। शब्दस्य आनन्द्यदोषः अपि भवति, व्यभिचारः अपि भवति। यतोहि अग्निः इति शब्दः यङ्कञ्चन अर्थं प्रतिपादयति चेत् व्यभिचारदोषः भवति। समयापेक्षया एव अर्थप्रतिपादनं कुर्यात् अग्निशब्दः। समयं विना यङ्कञ्चन अर्थं प्रतिपादयति चेत् तत्र व्यभिचारदोषः सम्भवति, आनन्ददोषः भवति। अग्निशब्दस्य तर्हि कति अर्थाः? यङ्कञ्चन अर्थं प्रतिपादयति। गङ्गाशब्दस्य तीरमिति अर्थः एकः। एवं भिन्नभिन्नस्थले गङ्गाशब्दस्य लक्षणा यत्र यत्र सम्भवेत्, लिङ्गार्थः यत्र यत्र सम्भवेत्, सः सर्वः अपि गङ्गाशब्दस्य अर्थः इति वक्तव्यं स्यात्। गतोक्तमर्थः इत्यत्र गतः अर्थः इति गतः अर्थमर्थः इति त्रयः शब्दाः सन्ति। तेषां पञ्चावतरणं इति अर्थः। गतशब्दस्य का अर्थः? गतवान् पञ्चावतरणं कुरु इति अर्थः। एकस्य शब्दस्य कति अर्थाः? कोशः लेखितुं न शक्यते।
कश्चित् निर्णयम् आस्थातुं न पारयति। अतः विद्यायाः व्यापारस्य काचित् सीमा परिकल्पनीया भवति, स्वीकर्तव्या भवति। तत् भाषाः अपि स्वीकुर्वन्ति, तेषामपि तथा एव अभिप्रायः। समयश्च तावती एव, अर्थात् सामान्यार्थे न विशेषांशे आनन्द्यात् व्यभिचाराश्च एकस्य। ततः विशेषरूपे वाक्यार्थे तात्पर्यशक्तिः परस्परान्विते सामान्यानि अन्यथा सिद्धेः विशेषं गमयन्ति इति न्यायः। मीमांसकानां मतेनैव दर्शयामि। मीमांसकाः इत्थं वदन्ति, चैत्रो ग्रामं गच्छति इति वाक्ये सामान्यत्वार्थः तस्य जनः, जनपदः, जनपदम् इत्यादि। एवं सामान्यः उपस्थितवेदः अर्थखण्डाः। इदानीं तात्पर्यशक्तिः प्रवर्तते, वाक्यार्थं योजयितुं प्रवर्तते। तदा विरोधः न प्रतीतः, सम्बन्धं कल्पयति। तात्पर्यशक्तिः अभिलाषमर्थं न करोति, यावत् स्वकार्यं तावत् पर्यन्तमेव व्याप्नोति अभिधा। मनुष्यः यत्र कुत्रापि जिह्वाप्रसारं करोति, शब्दः न तथा करोति। स्वकार्यं किं तावदेव करोति। वृद्धाः किमुक्तवन्तः तावदेव करोति, अथवा ईश्वरः किमुक्तवान् सृष्टिकाले तावदेव। नैयायिकरीत्या पुरुषकृतसङ्केतः इत्यपि भवति, न श्रुतं वा भवद्भिः? तर्कसङ्ग्रहे अस्ति पुरुषकृतसङ्केतः अपि भवति। दिक्थादिशब्दाः नामकरणं क्रियते वर्तमाने। पुरुषकृतसङ्केतः, तत् पुरुषः यथा कृतं तथैव करोति। तस्मात् तत्र अभिधा पर्यवसिता भवति। अत्रत्या अभिधा येन मुक्त्वा पर्यवसिता, अत्रत्या येन मुक्त्वा, अत्रत्या येन मुक्त्वा पर्यवसिता। वाक्यार्थेन अस्माकं कार्यसिद्धिः वाक्यार्थः येन क्रियते तात्पर्यवृत्त्या, तात्पर्यवृत्तिः प्रवर्तते। तत्र विरोधः नास्ति वा अर्थानां मध्ये इति पश्यतु। नास्ति चेत् सम्बन्धः अर्थात् प्रतिपादितानाम् अर्थानाम् अन्वयकल्पिका वृत्तिः तात्पर्यवृत्तिः। अन्वयमात्रं करोति। अन्वये चेदपि अखण्डवाक्यार्थः आहार्य निश्चयेन भवति। मनसा तथा आश्रियते, मनात् अध्यासते। अखण्डवाक्यार्थः अयं वाक्यार्थः अनुकूलरीत्या कुर्मः। मीमांसका तु भावना भवति, भावनास्य क्लेशः भवति। चैत्रकर्तृक जनपद कर्मक गमनम्। अयम् अर्थः विशेषः। अयं वाच्यः सामान्यः। मीमांसकानां मतभेदः। ततः विशेषरूपे वाक्यार्थे तात्पर्यशक्तिः
विशेष रूपे वाक्यार्थे तात्पर्य शक्ति अभिलाषक्ति न परस्पर अन्विरे वाक्या परस्पर अन्विरा अर्था तत्र तात्पर्यशक्ति विरोधः अस्ति चेत् तात्पर्यशक्तिः एकवारं सूक्ष्मं यथा वयमत्र प्रविष्टा ज्वल्यते तदा गता ये शम्भुः आगच्छति पुनः विरोधः अस्ति न गच्छामः तात्पर्यशक्तिः तादृशी अभिधया वा लक्षणया वा ये अर्थाः उपस्थाप्यन्ते तेषाम् अन्वयकल्पनं तात्पर्यशक्तिः तादृशी विरोधस्य कृत्ये तिष्ठति अन्यम् आह्वयति लक्षणाशक्तिः उत्तिष्ठति अन्यमर्थम् उपस्थापयति तदा सम्बन्धकल्पनं शक्यं वा इति चिन्तयति सम्बन्धकल्पनं शक्यं चेत् वाक्यार्थम् उत्पादयति परस्पर अन्विते वाक्यार्थे तात्पर्यशक्तिः तत्र न्यायः उद्धृतः मीमांसकानामेव अयं सामान्यानि अन्यथा सिद्धेः विशेषं गमयन्ति इति न्यायः यानि सामान्यानि अत्र सन्ति तानि विशेषं गमयन्ति इति कश्चित् न्यायः किमर्थम् अन्यथा सिद्धिप्रसङ्गः स्यात् सत्य तो एते अर्थाः किमर्थम् अत्र स्थिताः वा इति प्रश्नः किमर्थं स्थिताः इमम् अर्थं गमयितुं स्थिताः न गमयन्ति चेत् व्यर्थः स्यादेव किमस्ति सञ्जितमपि कर्तुं शक्यते अन्यथा सिद्धिः स्यादिति अपवादस्यापत्तिः तस्मात् सामान्यानि किं कुर्वन्ति अन्यथा वाच्यार्थः अयमर्थः किमर्थमत्र प्रस्तुतः इममर्थं प्रतिपादयितुं प्रस्तुतः अयमर्थः एतैः न प्रत्याह्यते चेत् सिद्धिः एव न भवति स्वार्थसिद्धिः न भवति अन्यथानुपपत्तिः इत्युच्यते अन्यथा असिद्धेः अन्यथा यत्किंचित् अर्थसिद्धिः मा भूत् इति कारणात् वा सामान्यानि इममर्थं गमयन्ति अन्यथा सिद्धेः नाम अन्यथा यत्किंचित् अर्थसिद्धिः स्यात् इति आपत्तिवशात् एते अर्थाः इममर्थं गमयन्ति तिष्ठति इति भावः यदि सामान्य विशेषं न प्रतिपादयति तर्हि सामान्यस्य सामान्यत्वमेव न सिद्ध्यति व्यर्थं तत् कश्चित् उद्यानं गत्वा जलसेकं कुर्यात् उद्यानं गत्वा जलसेकं न करोति चेत् उद्यानगमनमेव व्यर्थं भवति जलसेकार्थं गमनं प्रारब्धं गमनं कृत्वा स्थितवान् जलसेकमेव न करोति चेत् गमनं व्यर्थं स्यात् खलु गमनस्य अन्यथा सिद्धिः मा भूत् गमनस्य अन्यथा रूपापत्तिः मा भूत् इति कारणात् जलसेकः तेन कर्तव्यः एवमेव अत्र तत्र च द्वितीयकक्षायां भ्रम इति विध्यतिरिक्तं न किञ्चित् प्रतीयते तत्र च द्वितीयकक्षायां भ्रम इति विध्यतिरिक्तं न किञ्चित् प्रतीयते एषा प्रथमकक्षा प्रथमस्तरः अयं केवलं वाक्यार्थोपस्थाः वाक्यार्थाखण्डशः तात्पर्यशक्तीनानि अर्थानाम् अखण्डतां जनयति
तदेवतः तेषां भाषया कथयति तत्र च द्वितीयकक्षायां भ्रम इति इत्यतिरिक्तं न किञ्चित् प्रतीयते। भ्रम इति विधिः यः अस्ति तत् अतिरिक्तं न प्रतीयते, अर्थात् विधिमात्रं प्रतीयते। भ्रमधार्मिकं श्रद्धा पुष्कुनता मार्गाद्यतेन गोदावान लता गहनवासिना दृष्टसिंहेन। ये वाक्ये पूर्वं शब्दैः स्वस्य अर्थाः उपस्थापिताः। तात्पर्यशक्तिः किं करोति? धार्मिककर्तृक भ्रम विधिं जनयति। धार्मिककर्तृक गोदाभिराधिकरणक विधिं जनयति। द्वितीयकक्षायां विधिः प्रतीयते। अन्वयमात्रस्यैव प्रतिबन्धत्वात्। द्वितीयस्तरे केवलम् अन्वयः प्रतिबन्धः, अन्वयः न प्रतिबन्धः इति वक्तुं न शक्यते। अग्रे सः सम्यक् प्रकटते। मीमांसकैः उक्तं दृष्टधार्मिकादिपदप्रयोगेन वैपरीत्यसम्बन्धेन लक्षणा भवति, तत् न भवति। न हि गंगायां कोशः सिंहो वधुः इत्यत्र यथा अन्वेन एव बभूषण प्रतिपन्यते योग्यताविरः, तथा तव भ्रमण निषेधाश्वा सिंहेन ततः तदिदानीं भ्रमण निषेध कारण वैकल्या भ्रमणं सवोचितम् इति अन्वयस्य कार्यम्। द्वितीयकक्षायां लक्षणामाश्रयन्ते मीमांसकाः। लोचनकाराः कृते तथा भवद्भिः वक्तुं न शक्यते। गङ्गायां घोषः इति वाक्ये गङ्गाशब्दः यः तत्र घोषशब्दः गङ्गायां तत्र स्थातुम् अन्वयं प्राप्तुकामः तिष्ठति, किन्तु बुभूषन्नेव प्रतिबन्धते। अन्वयः तत्र बुभूषन् प्रतिहन्यते, भवितुम् इच्छन् प्रतिहन्यते। सिंहो वधुः इत्यत्रापि तथा एव अग्रेयमाणवः लक्षणार्थनं यत्किञ्चित् उभयं किमर्थं प्रदत्तवान् चेत् एकत्र गौणी तत्र शुद्धा लक्षणा लक्षणावृत्तिः गौणीवृत्तिः। अन्वयः एव बुभूषन् प्रतिहन्यते, किमर्थं योग्यताविरः। किन्तु अत्र न तथा न इति पूर्वमेव अस्ति, तत् स्मरणीयम्। अस्माकम् अध्ययनकाले कश्चित् अध्यापकः आसीत्, दीर्घपूर्वपक्षायः भवति, तत् पठति एकवारं, तदर्थम् एवमेवम् इति कथयति, तत्र नकारमेकं त्यक्त्वा तथा किं भवति, सिद्धान्तपक्षः भवति। तदा तेन किं ज्ञापितः एवं नकारः अस्ति, तर्हि भवन्तः इदानीं वैपरीत्येन स्वीकरोतु समाप्तम्। नकारः अस्ति वा? ओ अस्ति, तर्हि इदानीं मया यदुक्तं तद् वैपरीत्येन स्वीकरोतु। एवं तु भवति, प्रायः प्रतिवर्गं तथा भवति। नकार एव न स्वीक्रियते, न च इति आरभ्यते। तथा तव भ्रमण निषेधा सहस्वा सुवेन हतः। अत्र पुष्पं पत्रं यद्यत् पूजासामग्री वस्तु सम्यक् लभ्यते। धार्मिकः सर्वदा अत्र आगच्छति, किन्तु मध्ये कदाचित् तस्य शुनकः तत्र उपस्थितः।
सदा किं जातमस्ति अस्तेदानीं चिन्ता जाता शुनकात् एतेन तथा शुनकात् गिरवः बहवः गृहो आगच्छन्ति गेट् पुरस्तात् शुनकं गृह्णातु हो एवं निद्रितः अस्ति शुनकः गृह्णातु ततः किं जातमस्ति इति वयं भीत्या पश्यामः शुनकं गृह्णातु इति कीदृशः जनाः अयं धार्मिकः साधनः शुनकः अस्ति चेत् नैव तस्मात् तत्र मार्गे भ्रमणं निषिद्धवान् धार्मिकः एतेन मार्गेण न गन्तव्यम् एतत् फलमेव त्यक्तव्यं मास्तु इति कदाचित् मध्ये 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 आगच्छति मध्ये मध्ये आगच्छति तदागमनमपि तस्याः प्रियः क्लेशाय जातः विघ्नः जायमानः तर्हि भ्रमणं प्रतिदिनं न क्रियते कदाचित् साप्ताहिकं भ्रमणं वा पाक्षिकं भ्रमणं वा भवति एवं भ्रमणनिषेधातः श्वा शुनकायः सः सिंहेन हतः कल्यां भ्रमण निषेध कारण वैकल्या भ्रमण प्रतिषेधस्य कारणं यः शुनकः तस्य प्रनाश वैकल्या नाशकारणात् भ्रमणं तव युक्तमिदानीं सत्यं तथैव भाति धार्मिकः प्रथमं यदा शृणोति तदा तथैव तव भ्रमणं तवेदितम् इति अन्वयस्य न ताचिक्षते अत एव मुख्यार्थभावः अत्र न प्रशंस्या इति विपरीतलक्षणानाः अवसरः अत एव अत्र मुख्यार्थभावः न शङ्कनीयः अत एव वैपरीत्यसम्बन्धेन लक्षणाः अत्र स्वीकर्तव्या इति यदुक्तं भवति न भवति भ्रमणं यत् त्यक्तवान् अस्ति तद् भ्रमणे इदानीं सिद्ध्यति भ्रमति भ्रमणं मातुरो इति न भवतु वा असौ पुनः सः किमुक्तवान् अस्ति भ्रमणं भ्रमधार्मिक इत्यादि लोट् प्रयोगः तस्मिन् अर्थे इति चेत् अतितर्कार अनुज्ञ वाच्यार्थे तथा विधिः अनुज्ञार्थः भवतु वा असौ तथापि द्वितीयस्थानसङ्क्रान्तावदसौ न भवति भवतु वा असौ भवदुत्तरीत्या लक्षणा भवतु पृच्छतु दुर्जनः तथापि द्वितीयस्थानसङ्क्रान्ता तावदसौ न भवति द्वितीयस्थानसङ्क्रान्ता सामान्यतः लक्षण द्वितीयकक्षायां मीमांसकमते गंगायां घोषः वाच्यार्थः कः गंगाजलप्रवाहे आवीरजनपदः अस्ति तर्हि तत्र अभिधायाः सन्ति त्रिषु शब्देषु ताः पृथक् पृथक् सन्ति पृथक् पृथक् कृतं स्वं अर्थं प्रतिपादयति तर्हि तत्र अर्थानां खण्डाः उपस्थापिताः तदा तात्पर्यशक्तिः एकवारं वाक्यार्थं कर्तुं प्रवृत्ता विरोधा पार्श्वे एव तिष्ठति तदा द्वितीयतः वाक्यार्थेषु अर्थान् उपस्थापयति लक्षणम् द्वितीयकक्षायां लक्षणं भवति मीमांसकमते तत् सिद्ध्यति एषा तत् तथापि द्वितीयस्थानसङ्क्रान्ता तावदसौ न भवति लक्षणा कदाचित् क्रियते चेदपि अत्र द्वितीयस्थाने सा न भवति द्वितीयस्थाने वाच्यार्थः पीतप्रत्ययः किमर्थं तथा मुख्यार्थपदायां
लक्षणायाः प्रकृतिः मुख्यार्थबाधा अस्ति चेत् लक्षणायाः तत्र स्वीकारः भवति। बाधा च विरोधप्रतीतिः मुख्यार्थ तत्र बाधः इति यः उच्यते अस्माभिः, बाधः नाम तात्पर्यः विरोधप्रतीतिः। सर्वत्र तथा भवति, विरोधः भवति, अन्वयः न भवति इत्यस्य अर्थः विरोधः, अर्थानां मध्ये विरोधः। न च अत्र परार्थानां स्वात्मनि विरोधः। ब्रह्मधार्मिक इत्यादि स्थले पदैः प्रतिपादितानाम् अर्थानां स्वात्मनि विरोधः नास्ति। विरोधः द्विविधः भवति। परापेक्षः विरोधः स्वस्मिन्नेव विरोधः भवति। यथा मम देहं कश्चित् अन्यः कश्चित् आगत्य चिन्त्यात्, परेण कृतः विरोधः। मम देहे कश्चित् पित्थर्पः उत्थितः देहं पीडयति, स्वस्मिन् उत्पन्नः विरोधः मां पीडयति। पश्यन्तु, ब्रह्मणः लक्षणे वक्तव्ये प्रजातीय विजातीय स्वगतभेद रहितं ब्रह्म। स्वगतभेदोऽपि सूच्यते, तथैव उक्तमस्ति खलु, स्वगतभेदरहितम्। एषः कथयति पदार्थानाम् अत्र स्वात्मनि विरोधः नास्ति। ब्रह्मधार्मिकं श्रद्धा इत्यादि स्वात्मनि विरोधः नास्ति। न परस्परं विरोधः अस्ति इति वार्ताः उक्तवन्तः। परस्परं विरोधः, अस्य अर्थस्य विरोधः एतेन अर्थेन साकं भवति। दृष्टसिंहः अस्ति, तत्र भ्रमः धार्मिक इत्युक्तं। धार्मिक इति अर्थः दृष्टसिंहः इति यः अर्थः अस्ति, विरोधः प्रतीयते। परस्परं विरोधः, अर्थस्य स्वात्मनि विरोधः नास्ति इति चेत् सोऽयं अन्वये विरोधः प्रत्येतव्यः। परस्परविरोधो वा सः अन्वये प्रत्येतव्यः। तत् एक्स्ट्रा केस् अस्ति, तदिदानीं विचारयामः। मीमांसकाः लक्षणसाम्राज्य चक्रवर्तिनः वयमिति मन्यन्ते। योजनकारस्य गोष्ठ्यां भग्नमुखाः सन्तः यो सत्येदे न लब्धम्। कान्फरेन्स् मध्ये सभायाम् एतावान् अङ्कः स्यात् मिनिमम्, तथा चेत् सत्यं, यथा न लभ्यते। मीमांसकाः तावदपि प्रतिपादयितुं न शक्नुवन्ति। लक्षणासाम्राज्यम् अस्माकमेव, लक्षणामुद्दिश्य अन्यः मुखं न उद्घाटयेत् इति खण्डतः न उक्तं चेदपि तादृशवाक्यानि वदन्ति सर्वत्र। पेटेण्ट् अस्ति वा भवता लक्षणाय? परस्परं विरोधः भवति प्रदर्श्यते वा, तर्हि अन्वये विरोधः प्रत्येतव्यः। न च अप्रतिपन्ने अन्वये विरोधप्रतीतिः। बहु सम्यक् उक्तम्। न च अप्रतिपन्ने अन्वये विरोधप्रतीतिः न भवति। प्रतिपत्तिश्च अन्वयस्य न अधिकांशस्य तस्याः पदार्थप्रतिपत्तिवत्क्षीणायाः विरम्य अव्यापारः इति तात्पर्यस्य एव अन्वयः। तस्य स्वारस्यं सः महाभाष्यवाक्येन दर्शयति। तत्रैव अहं विवृणोमि। ननु अङ्गुल्यग्रे त्रयोदशशतम् इत्यत्रापि अन्वयप्रतीतिः स्यात्। अङ्गुल्यग्रे त्रयोदशशतम्, अंगुल्याः अग्रे करिवरशतं। करी नाम गजः। अंगुल्यग्रे
स्वप्ने न स्वप्ने जागृतावस्थायाम् अस्माभिः दृष्टम् अङ्गुल्यग्रे परिवर्तनम् अंगुल्यग्रे परिवर्तनम् इत्यत्रापि अन्वयप्रतीतिः स्यात् अन्वयप्रतीतिः वस्तुतः न भवति स्यात् किं न भवति अन्वयप्रतीतिः दशदानिवादिवाक्यवत् दशदानिवादिवाक्यं महावाक्यमस्ति खलु षडभूपाः दशदानिवाः एवं दशदानिवान् षडभूपाः षडभूपाः परस्परं सम्बन्धः नास्ति दशदानिवानि षडभूपाः एवमेवं किमपि दशदानिवादिवाक्येषु अन्वयप्रतीतिः भवति किन्तु प्रमाणान्तरेण सह अन्वयः प्रत्यक्षादिना बाधितः प्रतिपन्नोऽपि शुक्तिकायां रजतम् इव इति रवगमकारिणः वाक्यस्य प्रामाण्यम् रोचनकालः विरोधः वक्तव्यः इति भवता उक्तम् विरोधः कदा भवति अन्वयस्वीकारात् पूर्वं वा परं भवता उक्तम् रोचनकाराः उक्तवन्तः अन्वयात् परं विरोधः विरोधः अस्ति इति कारणेन अन्वयः न भवति न विरोधप्रतीतिः अन्वयात् परम् भवान् पादरक्षा आपणं गच्छति पादरक्षामेकां क्रीणाति न स्वीकृतवान् एतत् प्रदर्शयतु इति उक्तवान् तत्र मम पादः सम्यक् न प्रविशति न तिष्ठति इति भवान् कथं परीक्षति एकवारं पादं प्रसार्य परीक्षति अत्र अर्थानां परस्परं विरोधः अस्ति इति प्रथमम् अन्वयं कल्पयतु अन्वयं कल्पयन् अत्र न भवति इति परं ज्ञायते कथं कथयन्ति रोचनकाराः न च अप्रतिपन्ने अन्वये विरोधप्रतीतिः प्रतिपत्तिश्च अन्वयस्य नाविभाषस्य अन्वयस्य प्रतिपत्तिः अपि अभिधानशक्त्या न भवति भवतां मते तात्पर्यशक्त्या अन्वयप्रतिपत्तिः तस्याः अर्थात् अभिधायाः पदार्थ तात्पर्यशक्त्याः पदार्थप्रतिपत्तिविवक्षीणायाः विरम्य अव्यापारः तात्पर्यशक्तिः पदार्थप्रतिपत्तिं कारयित्वा उपक्षीणा भवति अन्वयप्रतिपत्तिः तात्पर्यशक्त्या एव विरोधः तात्पर्यवृत्त्या न विरोधः प्रमाणान्तरेण तात्पर्यशक्त्या एव अन्वयप्रतिपत्तिः अभिधानशक्त्या अन्वयप्रतिपत्तिः न तर्हि द्वितीयस्तरे तात्पर्यशक्तेः प्रक्रिया लक्षण द्वितीयस्थानाक्रान्ता न भवति अन्वयप्रति सम्भवति वा न वा इति चतुर्थ चतुर्थस्य द्वितीयस्थानसङ्क्रान्ता लक्षणाशक्तिः न भवति ननु एवम् अंगुल्यग्रे करिवर्षकम् इत्यत्र अन्वयप्रतीतिः स्यात् भवतु न भवति एव अंगुल्यग्रे करिवर्षकम् इति यदा वाक्यम् उच्चारितम्
तदा अंगुली अग्र अधिकरणकं करिवरशतम् इति मनसि प्रतीतिः भवति ततः परं प्रमाणान्तरेण बाध्यते। दशनादिवादिवाक्येषु अन्वयप्रतीतिः भवति प्रमाणान्तरेण बाध्यते। विरोधः तात्पर्यशक्त्या न, विरोधः अन्यप्रमाणबलात्। गंगायां दोषः तात्पर्यशक्त्या न विरोधप्रतीतिः। गंगायां दोषः साधुं न शक्यः इति अस्माभिः प्रत्यक्षानि प्रमाणमस्ति लोके। तद्दृष्ट्या किं जातं, शब्दोपस्थापितः अर्थः बाधितो भवति। इदानीं क्रमशः गच्छन्नस्ति, वचनकारः सम्यक् प्रतिपादितः, स्टेप् बै स्टेप् गच्छन्नस्ति। इदानीम् अन्तिममर्थं न स्पृष्टवान्। दशनादिवादिवाक्यवत् कुतः अन्वयप्रतीतिः न भवति एव। दशनादिवादिवाक्येषु अन्वयः भवति, किन्तु अन्वयः बाध्यते। तात्पर्यशक्त्या बाध्यते वा न, किन्तु प्रमाणान्तरेण सह अन्वयः प्रत्यक्षादिन बाधितः प्रतिपन्नः, अन्वयः प्रतिपन्नः अपि प्रमाणान्तरेण बाधितो भवति। शुक्तिकायां रजतम् इव, शुक्तिकायां पूर्वं रजतं दृष्टं, किन्तु प्रमाणान्तरेण बाधितम्। रज्जौ सर्पं, मरीचिकायां जलं प्रमाणान्तरेण बाध्यते। तद्वदत्रापि मया पूर्वमुक्तः दृष्टान्तः बहु सम्यक् अस्ति। चप्पल् दृष्ट्वा एव अस्माभिः सर्वत्र मम पादस्य कथञ्चिदपि समन्वयः अत्र न भवति, पूर्वमेव निर्णयः स्वीकर्तुं न शक्यः। एकवारं पादं प्रसार्यः एवमस्ति। तस्मात् एकवारं गङ्गादिकरणको दोषः इति अन्वयः स्वीक्रियते मनसा, अनुभवोऽपि तथा एव, स्वीकरणानन्तरम् एवं न भवति, प्रमाणान्तरेण निष्कासनम्। परं